ॐ श्रौत्रारहन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र आदौ तावत् लोहितादिडाद्यः क्यष् इत्यत्र केचन सैद्धान्तिकाः विचाराः पठिताः। तत्र उक्तं यत् अत्र च्वेः इत्यनुवृत्त्या अभूततद्भावविषयत्वं लब्धं तच्च लोहितशब्दस्य एव विशेषणं भवति, न तु डाचः असम्भवात् इति। नाप्यादिशब्दग्राह्याणां तस्य प्रत्याख्यानात् अर्थात् आदिग्रहणं प्रत्याख्यानं वर्तते। प्रत्याख्यानपरवार्तिकञ्च तत्र पठितं लोहितडाज्भ्यः क्यश्वचनं भृशादिष्वितराणि इति। अपि च तत्र उक्तं न चैवं काम्यचः इव क्यशोऽपि ककारः श्रूयेत उच्चारणसामर्थ्यादिवाच्यं तस्यापि भाष्ये प्रत्याख्यानात् क्यचः ककारोऽपि तत्र प्रत्याख्यातः वर्तते। ततश्च पटपटायतेति डाचः उदाहरणं दृष्टं। तत्र च उक्तं यत् कृभ्वस्तियोगं विनापि अत्र डाच् भवत्येव। ततश्च डाजन्तात् क्यशो विधानसामर्थ्यात् इत्युक्तं, नाम कृभ्वस्तीनां विनापि डाच् भवति इति अस्मिन् विषये। ततः उक्तं यत् यत्तु लोहितश्यामदुःखानि हर्षगर्वसुखानि च मूर्छा निद्रा कृपाधूमाः करुणा नित्यचर्मणि इति अत्र श्यामादिभ्यः एतेभ्यः शब्देभ्यः क्यशि पदद्वयम् उदाहरन्ति, तद् भाष्यवार्तिकविरुद्धं भवति इति उक्तम्। अतः श्यामायते इत्यादीनि आत्मनेपदरूपाणि एव भवन्ति इत्युक्तम्। ततः सुखादयः शब्दाः वृत्तिविषये तद्वति वर्तन्ते। अतः सुखायते अर्थात् सुखवान् भवति इति अर्थः तस्य अवगन्तव्यः। ततः लिङ्गविशिष्टपरिभाषया लोहिनीशब्दादपि क्यश् भवति, लोहिनीयति लोहिनीयते इति रूपं तत्र भवति। ततः परं कष्टायक्रमणे इति सूत्रम् अस्माभिः पठितुमारब्धं। चतुर्थ्यन्तात् कष्टशब्दात् उत्साहे अर्थे क्यङ् स्यात् इति सूत्रस्य अर्थः दृष्टः। कष्टायक्रमते कष्टायते इति उदाहरणं तत्र दृष्टं। पापं कर्तुम् उत्सहते इति अर्थश्च तत्र दृष्टः। अत्र वार्तिककारस्य अभिमतम् अथवा वार्तिककारस्य परामर्शः कः नाम सत्रकक्षकष्टकृच्छ्रगहनेभ्यः कण्वचिकीर्षायाम् इति वक्तव्यम्। एवं रीत्या सूत्रे अयम् एतावान् विषयः इतोपि अपेक्षितः इति उक्तम्। कण्वन्नाम पापम् इत्युक्तं। सत्रादयो वृत्तिविषये पापार्थाः भवन्ति। तेभ्यः द्वितीयान्तेभ्यः चिकीर्षायां क्यङ् पापं चिकीर्षति इति अश्वपदविग्रहः एतेषां भविष्यति इत्युक्तम्। एतावान् भागः मूले विचारितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। सत्रादय इति द्वितीयान्तेभ्य इति चिकीर्षायां द्वितीयान्तस्य एव अन्वययोग्यत्वादिति भावः। कण्वशब्दस्तु सत्रादिशब्दानां कण्वपरत्वे तात्पर्यग्राहकः। केचित्तु कण्वेत्यविभक्तिकं कण्ववर्तिभ्य इति व्याचक्षते। अश्वपदविग्रह इति
वृत्तावेव सत्रादिशब्दानां पापवाचित्वादिति भावः। इदं कष्टशब्दादन्यत्र एव कष्टाय क्रमते इति तु स्वपदविग्रहोऽस्त्येव। भाष्ये एवं विग्रहं प्रदर्श्य सत्रादिषु विग्रहप्रदर्शनादित्याहुः इति एतावत्पर्यन्तः भागः अस्माभिः व्याख्याभागः गते पाठे पठितः। अयम् अस्मत्क्रमे 12 पाठः गतपाठः प्रवृत्तोऽभूत्। अधुना तावत् अस्मत्क्रमे तिङन्ते नामधातुप्रकरणस्य 13 पाठः तत्र आरब्धो भवति। तत्र 13 अस्मिन् पाठे आदौ तावत् सत्रकक्षकष्ट इति सूत्रगतानि यानि उदाहरणानि ये शब्दाः भवन्ति तान् शब्दानादाय रूपाणि कथयामः। ततः परं तत्र अग्रिमं सूत्रं वयं प्रवेक्ष्यामः। तत्र उक्तं खलु पापं चिकीर्षति इति अश्वपदविग्रहः भवति सर्वस्यापि अत्र। अतः सत्र इति शब्दात् क्यङि नाम वार्तिकद्वारा क्यङ् भवति अकृतसार्वधातुकयोः दीर्घत्वेन दीर्घे सति सत्राय इति क्यङन्तः नामधातुः अत्र सम्पन्नो भवति। पापं चिकीर्षति इत्येव अर्थः। सत्रायते, रावणः सत्रायते इति तत्र प्रयोगाः कर्तुं शक्यन्ते। अस्तु, लटि सत्रायते, सत्रायेते, सत्रायन्ते, सत्रायसे, सत्रायेथे, सत्रायध्वे, सत्राये, सत्रायावहे, सत्रायामहे। ततः लिटि सत्रायां चक्रे, सत्रायां चक्राते, सत्रायां चक्रिरे, सत्रायां चक्रिषे, सत्रायां चक्राथे, सत्रायां चक्रुड्वे, सत्रायां चक्रे, सत्रायां चक्रुवहे, सत्रायां चक्रिमहे। भुविलिटि सत्रायां बभूव, सत्रायां बभूवतुः, सत्रायां बभूवुः, सत्रायां बभूविध, सत्रायां बभूवथुः, सत्रायां बभूव, सत्रायां बभूव, सत्रायां बभूविव, सत्रायां बभूविम। असिलिटि सत्रायामास, सत्रायामासतुः, सत्रायामासुः, सत्रायामासिथ, सत्रायामासथुः, सत्रायामास, सत्रायामास, सत्रायामासिव, सत्रायामासिम। लुटि सत्रायिता, सत्रायितारौ, सत्रायितारः, सत्रायितासे, सत्रायितासाथे, सत्रायिताद्वे, सत्रायिताहे, सत्रायितास्वहे, सत्रायितास्महे। लृटि सत्रायिष्यते, सत्रायिष्येते, सत्रायिष्यन्ते, सत्रायिष्यसे, सत्रायिष्येथे, सत्रायिष्यद्वे, सत्रायिष्ये, सत्रायिष्यावहे, सत्रायिष्यामहे। ततः लोटि सत्रायतां, सत्रायेतां, सत्रायन्तां, सत्रायस्व, सत्रायेथां, सत्रायध्वं, सत्रायै, सत्रायावहै, सत्रायामहै। लङि असत्रायता, असत्रायेताम्, असत्रायन्ता, असत्रायथाः, असत्रायेथाम्, असत्रायध्वम्, असत्राये, असत्रायावहि, असत्रायामहि। विधिलिङि सत्रायेता, सत्रायेयातां, सत्रायेरन्, सत्रायेथाः, सत्रायेयाथां, सत्रायेध्वं, सत्रायेया, सत्रायेवहि, सत्रायेमहि। लुङि सत्रायिषीष्ट, सत्रायिषीयास्तां, सत्रायिषीरन्, सत्रायिषीष्ठाः, सत्रायिषीयास्थां, सत्रायिषीध्वं, सत्रायिषीय, सत्रायिषीवहि, सत्रायिषीमहि इति आशीलिङि। अधुना लुङि असत्रायिष्ट, असत्रायिषाताम्, असत्रायिषत, असत्रायिष्ठाः, असत्रायिषाथाम्, असत्रायिध्वम्, असत्रायिषि, असत्रायिष्वहि, असत्रायिष्महि। लृङि असत्रायिष्यत, असत्रायिष्येताम्, असत्रायिष्यन्त, असत्रायिष्यथाः, असत्रायिष्येथाम्, असत्रायिष्यध्वम्, असत्रायिष्ये, असत्रायिष्यावहि, असत्रायिष्यामहि। इमानि रूपाणि अत्र भवन्ति। ततः पापशब्दोऽपि अस्ति खलु वार्तिके। नैव, ततः पूर्वं कक्ष इति शब्दः वर्तते। एवं खलु पापशब्दस्तु नास्ति, कक्षशब्दः नाम पापशब्दस्तु अर्थार्थे नाम
पापं चिकीर्षति इति अर्थः सर्वत्र भवति। अस्तु, कक्षशब्दात् क्यङि पूर्ववत् कक्षाय इति ज्ञङन्तः नामधातुः भवति। अस्य रूपाणि वदामः। लटि कक्षायते, कक्षायेते, कक्षायन्ते, कक्षायसे, कक्षायेथे, कक्षायध्वे, कक्षाये, कक्षायावहे, कक्षायामहे। लिटि तत्रापि क्रीलिटि। कक्षायां चक्रे, कक्षायां चक्राते, कक्षायां चक्रिरे, कक्षायां चकृषे, कक्षायां चक्राथे, कक्षायां चकृढ्वे, कक्षायां चक्रे, कक्षायां चक्रिवहे, कक्षायां चक्रिमहे। भूलिटि कक्षायां बभूव, कक्षायां बभूवतुः, कक्षायां बभूवुः, कक्षायां बभूविध, कक्षायां बभूवथुः, कक्षायां बभूव, कक्षायां बभूव, कक्षायां बभूविव, कक्षायां बभूविम। ततः असिलिटि कक्षायामास, कक्षायामासतुः, कक्षायामासुः, कक्षायामासिथ, कक्षायामासत्थुः, कक्षायामास, कक्षायामास, कक्षायामासिव, कक्षायामासिम। लुटि कक्षायिता, कक्षायितारौ, कक्षायितारः, कक्षायितासे, कक्षायितासाथे, कक्षायिताध्वे, कक्षायिताहे, कक्षायितास्वहे, कक्षायितास्महे। लृटि कक्षायिष्यते, कक्षायिष्येते, कक्षायिष्यन्ते, कक्षायिष्यसे, कक्षायिष्येथे, कक्षायिष्यध्वे, कक्षायिष्ये, कक्षायिष्यावहे, कक्षायिष्यामहे। लोटि कक्षायतां, कक्षायेतां, कक्षायन्तां, कक्षायस्व, कक्षायेथां, कक्षायध्वं, कक्षायै, कक्षायावहै, कक्षायामहै। लङि अकक्षायता, अकक्षायेताम्, अकक्षायन्त, अकक्षायथाः, अकक्षायेथाम्, अकक्षायध्वम्, अकक्षाये, अकक्षायावहि, अकक्षायामहि। विधिलिङि कक्षायेत, कक्षायेयातां, कक्षायेरन्, कक्षायेथाः, कक्षायेयाथां, कक्षायेध्वं, कक्षायेय, कक्षायेवहि, कक्षायेमहि। आशीर्लिङि कक्षायिषीष्ट, कक्षायिषीयास्तां, कक्षायिषीरन्, कक्षायिषीष्ठाः, कक्षायिषीयास्थां, कक्षायिषीढ्वं, कक्षायिषीय, कक्षायिषीवहि, कक्षायिषीमहि। लुङि अकक्षायिष्ट, अकक्षायिषाताम्, अकक्षायिषत, अकक्षायिष्ठाः, अकक्षायिषाथाम्, अकक्षायिढ्वम्, अकक्षायिषि, अकक्षायिष्वहि, अकक्षायिष्महि। लृङि अकक्षायिष्यत, अकक्षायिष्येताम्, अकक्षायिष्यन्त, अकक्षायिष्यथाः, अकक्षायिष्येथाम्, अकक्षायिष्यध्वम्, अकक्षायिष्ये, अकक्षायिष्यावहि, अकक्षायिष्यामहि। समीचीनम्। इदानीम् अग्रे कष्टशब्दः भवति, तस्य रूपाणि अस्माभिः उक्तानि सन्ति। ततश्च कृच्छ्रशब्दः अग्रे भवति। तत्रापि पापं चिकीर्षति इत्येव अश्वपदविग्रहः। कृच्छ्रशब्दात् तत्र क्यङि कृच्छ्राय इति ङन्तः नामधातुः सम्पद्यते। अस्य लटि कृच्छ्रायते, कृच्छ्रायते, कृच्छ्रायेते, कृच्छ्रायन्ते, कृच्छ्रायसे, कृच्छ्रायेथे, कृच्छ्रायध्वे, कृच्छ्राये, कृच्छ्रायावहे, कृच्छ्रायामहे। लिटि क्रीलिटि कृच्छ्रायां चक्रे, कृच्छ्रायां चक्राते, कृच्छ्रायां चक्रिरे, कृच्छ्रायां चकृषे, कृच्छ्रायां चक्राथे, कृच्छ्रायां चकृढ्वे, कृच्छ्रायां चक्रे, कृच्छ्रायां चक्रिवहे, कृच्छ्रायां चक्रिमहे। भुविलिटि कृच्छ्रायां बभूव, कृच्छ्रायां बभूवतुः, कृच्छ्रायां बभूवुः, कृच्छ्रायां बभूविध, कृच्छ्रायां बभूवथुः, कृच्छ्रायां बभूव, कृच्छ्रायां बभूव, कृच्छ्रायां बभूविव, कृच्छ्रायां बभूविम। असिलिटि कृच्छ्रायामास, कृच्छ्रायामासतुः, कृच्छ्रायामासुः, कृच्छ्रायामासिथ, कृच्छ्रायामासत्थुः, कृच्छ्रायामास, कृच्छ्रायामास, कृच्छ्रायामासिव, कृच्छ्रायामासिम। लुटि कृच्छ्रायिता, कृच्छ्रायितारौ, कृच्छ्रायितारः, कृच्छ्रायितासे, कृच्छ्रायितासाथे, कृच्छ्रायिताध्वे, कृच्छ्रायिताहे, कृच्छ्रायितास्वहे, कृच्छ्रायितास्महे। लृटि कृच्छ्रायिष्यते, कृच्छ्रायिष्येते, कृच्छ्रायिष्यन्ते, कृच्छ्रायिष्यसे, कृच्छ्रायिष्येथे, कृच्छ्रायिष्यध्वे,
कृच्छ्रायिष्ये कृच्छ्रायिष्यावहे कृच्छ्रायिष्यामहे लोटी। कृच्छ्रायतां कृच्छ्रायेतां कृच्छ्रायन्तां कृच्छ्रायस्व कृच्छ्रायेतां कृच्छ्रायध्वं कृच्छ्रायै कृच्छ्रायावहै कृच्छ्रायामहै लङि। अकृच्छ्रायता अकृच्छ्रायेताम् अकृच्छ्रायन्ता अकृच्छ्रायथाः अकृच्छ्रायेताम् अकृच्छ्रायध्वम् अकृच्छ्राये अकृच्छ्रायावहि अकृच्छ्रायामहि विधिलिङि। कृच्छ्रायेता कृच्छ्रायेयातां कृच्छ्रायेरन् कृच्छ्रायेधाः कृच्छ्रायेयातां कृच्छ्रायेध्वम् कृच्छ्रायेय कृच्छ्रायेवहि कृच्छ्रायेमहि आशीलिङि। कृच्छ्रायिषीष्ट कृच्छ्रायिषीयास्तां कृच्छ्रायिषीरन् कृच्छ्रायिषीष्ठाः कृच्छ्रायिषीयास्तां कृच्छ्रायिषीढ्वम् कृच्छ्रायिषीय कृच्छ्रायिषीवहि कृच्छ्रायिषीमहि लुङि। अकृच्छ्रायिष्टा अकृच्छ्रायिषाताम् अकृच्छ्रायिषत अकृच्छ्रायिष्ठाः अकृच्छ्रायिषाताम् अकृच्छ्रायिढ्वम् अकृच्छ्रायिषि अकृच्छ्रायिष्वहि अकृच्छ्रायिष्महि लृङि। अकृच्छ्रायिष्यता अकृच्छ्रायिष्येताम् अकृच्छ्रायिष्यन्त अकृच्छ्रायिष्यथाः अकृच्छ्रायिष्येताम् अकृच्छ्रायिष्यध्वम् अकृच्छ्रायिष्ये अकृच्छ्रायिष्यावहि अकृच्छ्रायिष्यामहि। अन्तिमशब्दः वर्तते गहन इति वार्तिके। पापं चिकीर्षति इत्येव अश्वपदविग्रहः। अतः तत्र लटि नाम क्यङि गहनाय इति नाम कृसार्वधातुकयोर्दीर्घ इत्यादिकं कृत्वा गहनाय इति धातुः भवति अस्य लटि। गहनायते गहनायेते गहनायन्ते गहनायसे गहनायेथे गहनायध्वे गहनाये गहनायावहे गहनायामहे लिटि। गहनायां चक्रे गहनायां चक्राते गहनायां चक्रिरे गहनायां चकृषे गहनायां चक्राथे गहनायां चकृढ्वे गहनायां चक्रे गहनायां चक्रिवहे गहनायां चक्रिमहे भुविलिटि। गहनायां बभूव गहनायां बभूवतुः गहनायां बभूवुः गहनायां बभूविध गहनायां बभूवत्थुः गहनायां बभूव गहनायां बभूव गहनायां बभूविव गहनायां बभूविम असिलिटि। गहनायामास गहनायामासतुः गहनायामासुः गहनायामासिथ गहनायामासथुः गहनायामास गहनायामास गहनायामासिव गहनायामासिम लुटि। गहनायिता गहनायितारौ गहनायितारः गहनायितासे गहनायितासाथे गहनायिताध्वे गहनायिताहे गहनायितास्वहे गहनायितास्महे लृटि। गहनायिष्यते गहनायिष्येते गहनायिष्यन्ते गहनायिष्यसे गहनायिष्येथे गहनायिष्यध्वे गहनायिष्ये गहनायिष्यावहे गहनायिष्यामहे लोटि। गहनायतां गहनायेतां गहनायन्तां गहनायस्व गहनायेथां गहनायध्वं गहनायै गहनायावहै गहनायामहै लङि। अगहनायता अगहनायेताम् अगहनायन्त अगहनायथाः अगहनायेथाम् अगहनायध्वम् अगहनाये अगहनायावहि अगहनायामहि विधिलिङि। गहनायेता गहनायेयातां गहनायेरन् गहनायेथाः गहनायेयाथां गहनायेध्वम् गहनायेया गहनायेवहि गहनायेमहि आशीर्लिङि। गहनायिषीष्ट गहनायिषीयास्तां गहनायिषीरन् गहनायिषीष्ठाः गहनायिषीयास्तां गहनायिषीढ्वम् गहनायिषीय गहनायिषीवहि गहनायिषीमहि लुङि। अगहनायिष्ट अगहनायिषाताम् अगहनायिषत अगहनायिष्ठाः अगहनायिषाताम् अगहनायिढ्वम् अगहनायिषि अगहनायिष्वहि अगहनायिष्महि लृङि। अगहनायिष्यत अगहनायिष्येताम् अगहनायिष्यन्त अगहनायिष्यथाः अगहनायिष्येथाम् अगहनायिष्यध्वम्
अगहनायिष्ये अगहनायिष्यावहि अगहनायिष्यामहि इति इमानि रूपाणि एतद् वार्तिकगतानि भवन्ति। सर्वाणि अपि विशिष्टानि रूपाणि अस्माभिः इमानि दृष्टानि। पश्यन्तु, पापं चिकीर्षति इत्येव सर्वत्र अश्वपदविग्रहः। अतः तत्र सत्रायते अर्थात् पापं चिकीर्षति इत्येव अर्थः। कक्षायते पापं चिकीर्षति, कृच्छ्रायते पापं चिकीर्षति, गहनायते पापं चिकीर्षति इत्येव अर्थाः भवन्ति। कष्टशब्दविषये तु उक्तं तत्र किं कष्टाय क्रमदे इति तु स्वपदविग्रहः अस्त्येव। भाष्ये एवं विग्रहं प्रदर्श्य सत्रादिषु विग्रहः अप्रदर्शनात् इत्याहुः इत्युक्तम्। अस्तु, इदानीम् अग्रिमं सूत्रं वयं पठामः। क्यङ् प्रत्ययविधायकमेव वर्तते, परन्तु अर्थभेदः वर्तते, निमित्तानि भिन्नानि भवन्ति। तदर्थम् अग्रे इदानीं विशेषं पठामः। सूत्रं व्याख्याता इङ्गितं करोति मूलं प्रति। कर्मणो रोमन्थ, मूले पश्यामश्चेत् कर्मणो रोमन्थतपोभ्यां वर्तिचरोः इति अस्ति सूत्रम्। पदपरिचयम् आदौ प्राप्नुमः, पदविभागं। तत्र कर्मणः इति पञ्चम्यन्तं भवति। रोमन्थतपोभ्याम् इति पञ्चमी द्विवचनान्तं भवति। वर्तिचरोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति। तत्र रोमन्थश्च तपश्च, रोमन्थतपसि ताभ्यां रोमन्थतपोभ्यां, वर्तिश्च चर्च वर्तिचरौ तयोः वर्तिचरोः एवं विग्रहः ज्ञेयः इतरेतरयोगद्वन्द्वत्वात्। तत्र कर्मणो कर्तुः क्यं सरोपश्च इत्यतः क्यं इति अनुवृत्त्या लभ्यते। तत्र व्याख्याता कथयति, पश्यन्तु। वृतधातोः ण्यन्तात् धात्वर्थनिर्देशे इगुवक्तव्यः इति इकिवर्तिशब्दः। वृतु वर्तनार्थकः वृतु इति धातुः पठितः खलु अस्माभिः। सः ण्यन्तः अत्र स्वीक्रियते। तत्रापि ण्यन्तस्यापि धात्वर्थनिर्देशे इगुवक्तव्यः इत्यनेन इकानिर्देशः कृतः वर्तते। सम्यक्। इक्ष्तिपौ धातुनिर्देशे इत्यस्ति खलु, तस्यैव अनुवादः अस्ति, अनुवादपरम्। नैव, तत्र तु इक्ष्तिपौ धातुनिर्देशः, धातोः निर्देशाय इक्ष्तिपौ भवतः। अयं तु धात्वर्थनिर्देशे अस्ति इति व्यत्यासः अस्ति, एवं खलु। अतः तस्य अनुवादः अयम्, अथवा इदं वार्तिकम् अथवा इदं वचनं धात्वर्थनिर्देशे इगुवक्तव्यः इति साक्षात् वक्तुं न शक्नुमः। अस्तु, इति इकिवर्तिशब्दः। यद्यपि तत्र एकः विचारः मनसि आयाति, धातुग्रहणे धात्वर्थग्रहणमपि भवत्येव खलु। यतोहि अर्थः धातोः भिन्नः नास्ति खलु। अतः इक्ष्तिपौ धातुनिर्देशे इत्यस्य एव अनुवादः इदं वार्तिकम् इति अत्र चिन्तनं कर्तव्यं। नाम एवम् उच्यमाने क्वचित् काचित् अनिष्टापत्तिः भवति वा, सिद्धान्तानिष्टापत्तिः भवति वा इति द्रष्टव्यम्। अस्तु, तर्हि इकि वर्ति शब्दः सम्यक्। तत्र इकि परतः णिचः लुक् भवति तावदेव। अतः वस्तुतः ण्यन्तः वर्ति इति, ततः अपि इकि निर्देशः क्रियते। अतः णिचः लुकि सति वर्ति इत्येव आयाति इति चिन्तयन्तु। आवर्तनम् अर्थः। वर्ति इति धातोः अत्र कः अर्थः स्वीकृतः वर्तते? आवर्तनम् इति। तच्च कीदृशम् आवर्तनम् इति अनुपदमेव उदाहरणे स्फुटीभविष्यति। इदानीं चरधातुः नाम एषः वर्तिचरोः इति पदविषये कथयन्नस्ति। मूले मम किञ्चित् टङ्कणदोषः जातः अस्ति। वर्तिवरोः इति जातमस्ति, तथा नास्ति। तत्र वर्तिचरोः इति अस्ति। अतः तादृश
टङ्कणदोषः यदि भवतामपि जातः अस्ति तर्हि सः अपहर्तव्यः। अग्रे कथ्यते चरेः सम्पदादित्वात् भावे क्विप् इति। भावे भावार्थकः क्विप् अत्र भवति। समीचीनं। भावे नाम तद् धात्वर्थे एव क्विप्। यतोहि भावो नाम धात्वर्थः एवं खलु। कथयति वर्तिचर अनयोः द्वन्द्वात् सप्तमी। समीचीनं। च ऋ इति तत्रापि हल्त्वेन निर्देशः कर्तव्यः। च ऋ इति। अग्रे आवर्तने चरणे चेति लभ्यते इति तु वर्तिचरोः इति पदस्य विषये उक्तम्। इदानीम् अग्रे कथयति कर्मशब्देन कर्मकारकं विवक्षितं। नाम सूत्रे कर्मणः इति प्रथमं पदमस्ति पञ्चम्यन्तम् इत्युक्तं खलु। तत्र कर्मकारकं विवक्षितं वर्तते। द्वित्वे एकवचनं नाम द्वित्वविवक्षायाम् एकवचनमत्र प्रयुक्तं वर्तते। तदिदं च आर्षम्। अग्रे कथयति तथा च कर्मकारकवृत्तिभ्यां रोमन्थतपःशब्दाभ्याम् इति लभ्यते। यथासङ्ख्यमन्वयः नाम रोमन्थार्थे तत्र वर्तनार्थे रोमन्थ इति शब्दात् क्यं, चरणार्थे तपः इति शब्दात् च क्यं इत्येवं यथासङ्ख्यम् अत्र अन्वयः द्रष्टव्यः। तत्रापि रोमन्थतपःशब्दौ कीदृशौ अपेक्षितौ कर्मकारकवृत्ती अपेक्षितौ। नाम कर्मत्वं तयोः स्यात्। तच्च अनुपदमेव स्फुटीभविष्यति। कथं कर्मत्वं तयोः भवति इति उदाहरणे स्फुटीभविष्यति। तदाह एकक्षणम् आं सत्यं तदाह रोमन्थतपोभ्याम् इति तत्र सूत्रार्थः द्रष्टव्यः। रोमन्थतपोभ्यां कर्मभ्यां क्रमेण वर्तनायां चरणे चार्थे क्यं स्यात् इति। रोमन्थ अपि च तपस् इति आभ्यां शब्दाभ्यां वर्तनायां चरणे च अर्थे तद् अनुपदम् उदाहरणे स्फुटीभविष्यति। व्याख्याता कथयति रोमन्थमिति मूले पश्यन्तु। रोमन्थं वर्तयति रोमन्थायते। रोमन्थशब्दस्य अर्थं कथयति व्याख्याता उद्गीरणस्य निगीरणस्य वा मन्थः। रोमन्थ इति भाष्यम्। उद्गीरणस्य उदरादुपरि कण्ठद्वारा निर्गतस्य निगीरणस्य अपानद्वारा निर्गतस्य च मन्थः चर्वणं रोमन्थः इत्यर्थः। पशवः भवन्ति खलु उदरे विद्यमानं स्वीकृत्य निष्कास्य मुखं प्रति आनयन्ति, मुखे संस्थाप्य पुनः सम्यक् चरणं कृत्वा पुनः अन्तः प्रवेशयन्ति। एवमेव कश्चन कीटविशेषः भवति, सः तस्य अपानमार्गात् तत्र सूत्रविशेषम् अथवा कञ्चन पदार्थविशेषं निष्कासयति, तस्य जालमिव निर्माति, पुनः तस्यैव चर्वणं करोति इति। वर्तयति कथयति व्याख्याता वर्तयति आवर्तयति इत्यर्थः। मूले उक्तं खलु। रोमन्थायते इति भवति। रूपाणि आदौ कथयामः, ततः अत्र सैद्धान्तिकाः केचन सिद्धान्तः कश्चन अर्थपरः सिद्धान्तः कश्चन पठिष्यते अस्माभिः। आदौ रूपाणि कथयामः, यतोहि अत्र वार्तिकमपि अस्ति एकम् अर्थनिर्णायकं वार्तिकमेव। लटि तदेव रोमन्थशब्दात् क्यङि कृतसार्वधातुकयोर्दीर्घत्वेन दीर्घे च सति रोमन्थाय इति तत्र नामधातुः क्यङन्तः सिद्धो भवति।
रोमन्थायते रोमन्थायेते रोमन्थायन्ते रोमन्थायसे रोमन्थायेथे रोमन्थायध्वे रोमन्थाये रोमन्थायावहे रोमन्थायामहे लिटि रोमन्थायाञ्चक्रे रोमन्थायाञ्चक्रिरे क्षन्तव्यः क्रीडिटि पुनः वदामि रोमन्थायाञ्चक्रे रोमन्थायाञ्चक्राते रोमन्थायाञ्चक्रिरे रोमन्थायाञ्चक्रे रोमन्थायाञ्चक्राथे रोमन्थायाञ्चक्रिड्वे रोमन्थायाञ्चक्रे रोमन्थायाञ्चक्रिवहे रोमन्थायाञ्चक्रिमहे भुविलिटि रोमन्थायां बभूव रोमन्थायां बभूवतुः रोमन्थायां बभूवुः रोमन्थायां बभूव रोमन्थायां बभूवत्थुः रोमन्थायां बभूव रोमन्थायां बभूव रोमन्थायां बभूविव रोमन्थायां बभूविम असिलिटि रोमन्थायामास रोमन्थायामासतुः रोमन्थायामासुः रोमन्थायामासिथ रोमन्थायामासथुः रोमन्थायामास रोमन्थायामास रोमन्थायामासिव रोमन्थायामासिम लुटि रोमन्थायिता रोमन्थायितारौ रोमन्थायितारः रोमन्थायितासे रोमन्थायितासाथे रोमन्थायिताद्वे रोमन्थायिताहे रोमन्थायितास्वहे रोमन्थायितास्महे लृटि रोमन्थायिष्यते रोमन्थायिष्येते रोमन्थायिष्यन्ते रोमन्थायिष्यसे रोमन्थायिष्येथे रोमन्थायिष्यद्वे रोमन्थायिष्ये रोमन्थायिष्यावहे रोमन्थायिष्यामहे लोटि रोमन्थायतां रोमन्थायेतां रोमन्थायन्तां पुनः वदामि रोमन्थायतां रोमन्थायेतां रोमन्थायन्तां रोमन्थायस्व रोमन्थायेथां रोमन्थायध्वं रोमन्थायै रोमन्थायावहै रोमन्थायामहै लङि अरोमन्थयता अरोमन्थायता अरोमन्थायेताम् अरोमन्थायन्त अरोमन्थायथाः अरोमन्थायेथाम् अरोमन्थायध्वम् अरोमन्थाये अरोमन्थायावहि अरोमन्थायामहि विधिलिङि रोमन्थायेत रोमन्थायेयातां रोमन्थायेरन् रोमन्थायेथाः रोमन्थायेयाथां रोमन्थायेध्वम् रोमन्थायेया रोमन्थायेवहि रोमन्थायेमहि आशीर्लिङि रोमन्थायीशीष्ट रोमन्थायीशीयास्तां रोमन्थायीशीढ्वम् रोमन्थायीशीष्ठाः रोमन्थायीशीयास्थां रोमन्थायी क्षन्तव्यः पुनः वदामि रोमन्थायीशीष्ट रोमन्थायीशीयास्तां रोमन्थायीशीरन् रोमन्थायीशीष्ठाः रोमन्थायीशीयास्थां रोमन्थायीशीढ्वम् रोमन्थायीशीय रोमन्थायीशीवहि रोमन्थायीशीमहि ततः लुङि अरोमन्थायिष्ट अरोमन्थायिषाताम् अरोमन्थायिषत अरोमन्थायिष्ठाः अरोमन्थायिषाथाम् अरोमन्थायिढ्वम् अरोमन्थायिषि अरोमन्थायिष्वहि अरोमन्थायिष्महि लृङि अरोमन्थायिष्यत अरोमन्थायिष्येताम् अरोमन्थायिष्यन्त अरोमन्थायिष्यथाः अरोमन्थायिष्येथाम् अरोमन्थायिष्यध्वम् अरोमन्थायिष्ये अरोमन्थायिष्यावहि अरोमन्थायिष्यामहि इति इमानि अत्र रूपाणि भवन्ति अग्रे वार्तिकमस्ति अत्र अर्थपरं किं हनुचलन इति वक्तव्यम् कथयति हनु अर्थात् तालु सम्यक् तच्चलने सत्येव अयं विधिः इत्यर्थः कथयति तथा च उदरगतं भक्षितं द्रव्यं तृणादिकं पुनः पुनराकृष्य तालुचलनेन चूर्णितस्य पुनः पुनः प्राशने प्राशनं भक्षणे रोमन्थशब्दात् क्यङिति फलितं तदाह चर्वितस्येति मूले पश्यन्तु चर्वितस्य आकृष्य पुनश्चर्वणमित्यर्थः कथयति हनुचलनेन भक्षितस्य उदरं प्रविष्टस्य पुनः अस्तु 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 एतत् जातम् अग्रे कीट इति मूले उक्तं खलु नेह कीटो रोमन्थं वर्तयति अत्र न भविष्यति कथयति व्याख्याता कथयति
इह हनुचलनाभावान् क्यङ् इति भावः तदेवोपपादयति अपानेति मूले पश्यन्तु। अपानप्रदेशात् निःसृतं द्रव्यमिह रोमन्थः एवं खलु। कार्पासादीनां निर्माणं करोति खलु कीटविशेषः, सः तस्य अपानप्रदेशात् तदेव निष्कासयति द्रव्यविशेषम् एवं खलु। तस्यापि रोमन्थनम् इति एव व्यवहारः वर्तते, परन्तु तत्र हनुचलनत्वं नास्ति। हनुचलनत्वं नास्ति इति कृत्वा रोमथशब्दात् क्यङपि न भवति एवं खलु। ततः उच्यते तदश्नातीति कैयटः, तद् खादति यः कीटः इति अर्थः भवति, रोमन्थं वर्धयति इत्येतस्य। परन्तु न्यासकारः हरदत्तौ तु तथा न, तौ किं कथयत, वर्तुलं करोति इत्यर्थः इति न्यासकारः हरदत्तौ, नाम निष्कासितस्य तस्य द्रव्यविशेषस्य वर्तुलं, नाम सूत्रं निर्माय तस्य वर्तुलम् इव करोति इति आभ्याम् अत्र अर्थः प्रतिपाद्यते। अतः कैयटमते न्यासकारहरदत्तयोः च अर्थे, नाम अर्थकरणे मतभेदः वर्तते। समीचीनं। पुनश्च अत्र वार्तिकम् एकम्, इदानीं तत्र रोमन्थशब्दविषये सम्पन्नम्, इदानीं तपश्शब्दविषये वर्तते। तस्य च अर्थः तपस् इत्येतस्य च सम्बन्धः चरणार्थेन वर्तते। तत्र कथयति तपसः परस्मैपदञ्च, व्याख्याता कथयति इति वार्तिकम्। अग्रे कथयति तपश्शब्दः कर्मकारकवृत्तिः पूर्वसूत्रोच्चारणे क्यङन् लभते एवं खलु। पूर्वसूत्रात् चरणे चरगतिभक्षणयोः इति भवति खलु। क्यङन् लभते कथयति ङित्वप्रयुक्तम् आत्मनेपदं बाधित्वा परस्मैपदमेव लभते इत्यर्थः। केन? एतेन वार्तिकेन इति भावः। तपस्यति इति, नाम तपश्चरति, तत्र भक्षणार्थः नास्ति, यतोहि तपसः भक्षणम् अशक्यम्। अस्तु, तपस्यति इति, तपस् इत्यतः क्यङि सति तपस्य इति जायते एवं खलु। कथयति प्रातिपदिकादेव अस्य क्यङुत्पत्तेः अन्तर्वर्तिविभक्त्यभावात् नह्येति नियमाच्च पदत्वाभावान् ऋत्वमिति भावः इति उच्यते। वस्तुतः कर्मभ्याम् इत्युक्तं खलु। कर्म अत्र प्रातिपदिकरूपमेव अपेक्षितं, सुबन्तत्वम् अपेक्षितम् इति नास्ति इति व्याख्यातुः अभिमतम्। एवं खलु। कथं नह्ये इति नियमाच्च, अस्तु, नह्ये इति नियमः एव युक्तः इति चिन्तयामः। नाम के परतः नान्तं चेदेव पदत्वं भवति, नान्यथा। अतः प्रकृते पदत्वाभावात् न ऋत्वमिति भावः कथयति, ऋत्वं न भवति। अन्यथा तपोय इति भवति स्म, ऋत्वे पुनः उत्त्वे गुणादिकं कृत्वा तपोय इति अनिष्टः नामधातुः भवति स्म, तपोयति इति रूपं भवति स्म, परन्तु अत्र ऋत्वं न भवति। तत्र कारणम् उक्तमेव। अतः परस्मैपदे एव च रूपाणि भवन्ति, अतः रूपाणि वदामः। तत्र लटि तपस्यति तपस्यतः तपस्यन्ति, तपस्यसि तपस्यथः तपस्यतः, तपस्यामि तपस्यावः तपस्यामः, लिटि। तत्रापि क्रीलिटि तपस्यां चकार तपस्यां चक्रतुः तपस्यां चक्रुः, तपस्यां चकर्थ तपस्यां चक्रतुः तपस्यां चक्र, तपस्यां चकार तपस्यां चक्र तपस्यां चक्रुव तपस्यां चक्रिम, भुविलिटि। तपस्यां बभूव तपस्यां बभूवतुः तपस्यां बभूवुः, तपस्यां बभूविथ तपस्यां बभूवथुः तपस्यां बभूव, तपस्यां बभूव तपस्यां बभूविव तपस्यां बभूविम, असिलिटि।
तपस्यामास तपस्यामासतुः तपस्यामासुः तपस्यामासिथ तपस्यामासथुः तपस्यामास तपस्यामास तपस्यामासिव तपस्यामासिम लुटि तपस्सिता तपस्सितारौ तपस्सितारः तपस्सितास्सि तपस्सितास्थः तपस्सितास्थ तपस्सीतास्मि तपस्सीतास्वः तपस्सीतास्मः लृटि तपस्सिष्यति तपस्सिष्यतः तपस्सिष्यन्ति तपस्सिष्यसि तपस्सिष्यथः तपस्सिष्यथः तपस्सिष्यामि तपस्सिष्यावः तपस्सिष्यामः लोटि तपस्यतु तपस्यतात् तपस्यतां तपस्यन्तु तपस्य तपस्यतात् तपस्यतं तपस्यता तपस्यानि तपस्याव तपस्याम लङि अतपस्यत् अतपस्यताम् अतपस्यन् अतपस्यः अतपस्यतम् अतपस्यता अतपस्यम् अतपस्याव अतपस्याम विधिलिङि तपस्येत् तपस्येतां तपस्येयुः तपस्येह तपस्येतं तपस्येत तपस्येयं तपस्येव तपस्येम आशीर्लिङि तपस्यात् तपस्यास्तां तपस्यासुः तपस्याः तपस्यास्तं तपस्यास्ता तपस्यासं तपस्यास्व तपस्यास्म लुङि अतपस्यीत् अतपस्यिष्टाम् अतपस्यिषुः अतपस्यीः अतपस्यिष्टम् अतपस्यिष्टा अतपस्यिषम् अतपस्यिष्याव अतपस्यिष्याम लृङि अतपस्यिष्यत् अतपस्यिष्यताम् अतपस्यिष्यन् अतपस्यिष्यः अतपस्यिष्यतम् अतपस्यिष्यता अतपस्यिष्यम् अतपस्यिष्याव अतपस्यिष्याम ततः एवम् अस्मिन् सूत्रे एतावानेव विशेषः अत्र भवति इदानीं वयम् अग्रिमं सूत्रं पठामः सूत्रं भवति बाष्पोष्मभ्यामुद्वमने इत्यस्ति तत्र बाष्पोष्मभ्याम् इति पञ्चम्यन्तं प्रथमं पदम् उद्वमने इति च सप्तम्यन्तं पदान्तरम् बाष्पश्च उष्म च बाष्पश्च ऊष्म च तत्र ऊष्मन् इति नान्तं पदं भवति तत् नान्तं प्रातिपदिकं भवति तत्र बाष्पोष्मणी ताभ्यां बाष्पोष्मभ्यां समीचीनं व्याख्याता कथयति आभ्यां कर्मभ्याम् इति मूले उक्तं खलु आभ्यां कर्मभ्यां क्यं स्यात् कथयति कर्मणोरोमन्थतपोभ्यां वर्तिचरोः इत्यतः कर्मग्रहणमनुवर्तते इति बहवः व्याख्याता कर्मकारकवृत्तिभ्याम् इत्यर्थः मूले सूत्रार्थः द्रष्टव्यः आभ्यां कर्मभ्यां क्यं स्यात् परन्तु उद्वमनार्थे इति बहवः अयमर्थोऽपि अत्र ग्राह्यः तत्र उद्वमनं नाम यदा वयं क्वचित् पात्रे संस्थाप्य जलस्य क्वथनं कुर्मः खलु तदा बाष्पस्य गतिः ऊर्ध्वं प्रति भवति खलु बाष्पम् ऊर्ध्वम् आगच्छति अथवा बाष्पस्थाल्याम् अर्थात् प्रेशर् कुकर् मध्ये किमपि पक्तुं स्थापयामः चेत् तत् ऊर्ध्वं प्रति आगच्छति तर्हि तस्य बाष्पस्य ऊर्ध्वं प्रति आगमनं बहिः निस्सरणमेव उद्वमनम् इति सम्यक् तत्र उदाह्रियते मूले बाष्पम् उद्वमति बाष्पायते सम्यक् एवं खलु नाम बाष्पस्य ऊर्ध्वं प्रति उद्वमनं करोति इत्येतस्मिन् अर्थे बाष्प इति शब्दात् क्यङि सति दीर्घादिकं कृत्वा बाष्पाय इति नामधातुः भवति अत्र रूपाणि वदामः लटि बाष्पायते बाष्पायेते बाष्पायन्ते बाष्पायसे बाष्पायेथे बाष्पायध्वे बाष्पाये बाष्पायावहे बाष्पायामहे लिटि तत्रापि क्री लिटि बाष्पायां चक्रे बाष्पायां चक्राते बाष्पायां चक्रिरे बाष्पायां चकृषे बाष्पायां चक्राथे बाष्पायां चक्रिढ्वे बाष्पायां चक्रे बाष्पायां चक्रिवहे बाष्पायां चक्रिमहे भूलिटि
बाष्पायां बभूव बाष्पायां बभूवतुः बाष्पायां बभूवुः बाष्पायां बभूविथ बाष्पायां बभूवथुः बाष्पायां बभूव बाष्पायां बभूव बाष्पायां बभूविव बाष्पायां बभूविम एसिडिटी बाष्पायामासा बाष्पायामासतुः बाष्पायामासुः बाष्पायामासिथ बाष्पायामासतुः बाष्पायामासा बाष्पायामासा बाष्पायामासिव बाष्पायामासिम लुटि बाष्पायिता बाष्पायितारो बाष्पायितारः बाष्पायितासे बाष्पायितासाथे बाष्पायिताद्भे बाष्पायिताहे बाष्पायितास्वहे बाष्पायितास्महे लृटि बाष्पायिष्यते बाष्पायिष्येते बाष्पायिष्यन्ते बाष्पायिष्यसे बाष्पायिष्येथे बाष्पायिष्यध्वे बाष्पायिष्ये बाष्पायिष्यावहे बाष्पायिष्यामहे लोटि बाष्पायतां बाष्पायेतां बाष्पायन्तां बाष्पायस्व बाष्पायेथां बाष्पायध्वं बाष्पायेय बाष्पायै बाष्पायावहै बाष्पायामहै लङि अबाष्पायता अबाष्पायेताम् अबाष्पायन्ता अबाष्पायथाः अबाष्पायेथाम् अबाष्पायध्वम् अबाष्पाये अबाष्पायावहि अबाष्पायामहि विधिलिङि बाष्पायेत बाष्पायेयातां बाष्पायेरं बाष्पायेथाः बाष्पायेयाथां बाष्पायेध्वं बाष्पायेया बाष्पायेवहि बाष्पायेमहि आशीर्लिङि बाष्पायिषीष्ट बाष्पायिषीयास्तां बाष्पायिषीरन् बाष्पायिषीष्ठाः बाष्पायिषीयास्थां बाष्पायिषीष्ठं बाष्पायिषीय बाष्पायिषीवहि बाष्पायिषीमहि इति आशीर्लिङि अधुना लुङि अबाष्पायिष्ट अबाष्पायिषाताम् अबाष्पायिषत अबाष्पायिष्ठाः अबाष्पायिषाथाम् अबाष्पायिड्वम् अबाष्पायिषि अबाष्पायिष्वहि अबाष्पायिष्महि लृङि अबाष्पायिष्यत अबाष्पायिष्येताम् अबाष्पायिष्यन्त अबाष्पायिष्यथाः अबाष्पायिष्येथाम् अबाष्पायिष्यध्वम् अबाष्पायिष्ये अबाष्पायिष्यावहि अबाष्पायिष्यामहि समीचीनम् एवमेव अग्रे मूले उदाहरणं प्रदत्तम् ऊष्मायते नाम ऊष्म उद्वमति एवं विग्रहः कर्तव्यः तर्हि अत्र ऊष्मन् एतस्मात् क्यङि ऊष्मन्य न लोपः प्रातिपदिकान्तस्य न लोपः भवति अतः तत्र अकृतार्धधातुकयोर्दीर्घत्वेन दीर्घे सति ऊष्माय इति नामधातुः सिद्धो भवति रूपाणि वदामः लटि ऊष्मायते ऊष्मायेते ऊष्मायन्ते ऊष्मायसे ऊष्मायेथे ऊष्मायध्वे ऊष्माये ऊष्मायावहे ऊष्मायामहे तत्र लिटि तत्रापि क्रीलिटि ऊष्मायाञ्चक्रे ऊष्मायाञ्चक्राते ऊष्मायाञ्चक्रिरे ऊष्मायाञ्चकृषे ऊष्मायाञ्चक्राथे ऊष्मायाञ्चकृड्वे ऊष्मायाञ्चक्रे ऊष्मायाञ्चकृवहे ऊष्मायाञ्चकृमहे बहुलिटि ऊष्मायां बभूव ऊष्मायां बभूवतुः ऊष्मायां बभूवुः ऊष्मायां बभूविथ ऊष्मायां बभूवथुः ऊष्मायां बभूव ऊष्मायां बभूव ऊष्मायां बभूविव ऊष्मायां बभूविम असिलिटि ऊष्मायामास ऊष्मायामासतुः ऊष्मायामासुः ऊष्मायामासिथ ऊष्मायामासथुः ऊष्मायामास ऊष्मायामास ऊष्मायामासिव ऊष्मायामासिम लुटि ऊष्मायिता ऊष्मायितारौ ऊष्मायितारः ऊष्मायितासे ऊष्मायितासाथे ऊष्मायिताद्वे ऊष्मायिताहे ऊष्मायितास्वहे ऊष्मायितास्महे लृटि ऊष्मायिष्यते ऊष्मायिष्येते ऊष्मायिष्यन्ते ऊष्मायिष्यसे ऊष्मायिष्येथे ऊष्मायिष्यध्वे ऊष्मायिष्ये ऊष्मायिष्यावहे ऊष्मायिष्यामहे लोटि ऊष्मायताम् ऊष्मायेताम् ऊष्मायन्ताम् ऊष्मायस्व ऊष्मायेथाम् ऊष्मायध्वम्
ऊष्मायै ऊष्मायावहै ऊष्मायामहै। लङि लङि लुङि लृङि च आडजादीनाम् आटश्च इति स्मर्तव्यम्। औष्मायत औष्मायेताम् औष्मायन्ताम् औष्मायथाः औष्मायेथाम् औष्मायध्वम् औष्माये औष्मायावहि नैव औष्माये एवम् औष्मायावहि औष्मायामहि। विधिलिङि ऊष्मायेत ऊष्मायेयाताम् ऊष्मायेरन् ऊष्मायेथाः ऊष्मायेयाथाम् ऊष्मायेध्वम् ऊष्मायेय ऊष्मायेवहि ऊष्मायेमहि। आशीर्लिङि ऊष्मायिषीष्ठ ऊष्मायिषीयास्ताम् ऊष्मायिषीरन् ऊष्मायिषीष्ठाः ऊष्मायिषीयास्थाम् ऊष्मायिषीध्वम् ऊष्मायिषीय ऊष्मायिषीवहि ऊष्मायिषीमहि। लुङि आशीर्लिङि उक्तानि अधुना लुङि औष्मायिष्ट औष्मायिषाताम् औष्मायिषत औष्मायिष्ठाः औष्मायिषाथाम् औष्मायिध्वम् औष्मायिषि औष्मायिष्वहि औष्मायिष्महि। ततः लृङि औष्मायिष्यत औष्मायिष्येताम् औष्मायिष्यन्त औष्मायिष्यथाः औष्मायिष्येथाम् औष्मायिष्यध्वम् औष्मायिष्ये औष्मायिष्यावहि औष्मायिष्यामहि। समीचीनम्। ततः अग्रे वार्तिकमत्र वर्तते। फेनाच्चेति वाच्यं फेनशब्दस्यापि निवेशः कर्तव्यः इति भावः। उदाहर्यते फेनायते। व्याख्याता कथयति फेनम् उद्वमति इत्यर्थः। तत्र वयं फेनचूर्णं यदा वस्त्रप्रक्षालनाय स्थापयामः यन्त्रं चालयामः तदा फेनः उपरि आयाति खलु। अतः समुद्रस्य वीचयः यदा समुद्रतटस्थपाषाणैः सह तत्र सन्ताडिताः भवन्ति तदापि तत्र फेनोद्वमनं जायते। तत्समुद्रः करोति। अस्तु तर्हि अत्र फेन एतस्मात् क्यङि फेनाय इति नामधातुः सिद्ध्यति तस्य लटिरूपाणि वदामः। फेनायते फेनायेते फेनायन्ते फेनायसे फेनायेते फेनायेथे फेनायध्वे फेनाये फेनायावहे फेनायामहे। लिटि तत्रापि क्रीलिटि फेनायाञ्चक्रे फेनायाञ्चक्राते फेनायाञ्चक्रिरे फेनायाञ्चक्रिषे फेनायाञ्चक्राथे फेनायाञ्चक्रिड्वे फेनायाञ्चक्रे फेनायाञ्चक्रिवहे फेनायाञ्चक्रिमहे। भुविलिटि फेनायां बभूव फेनायां बभूवतुः फेनायां बभूवुः फेनायां बभूविथ फेनायां बभूवतुः फेनायां बभूव फेनायां बभूव फेनायां बभूविव फेनायां बभूविम। असिलिटि फेनायामास फेनायामासतुः फेनायामासुः फेनायामासिथ फेनायामासथुः फेनायामासा फेनायामास फेनायामासिव फेनायामासिम। लुटि फेनायिता फेनायितारौ फेनायितारः फेनायितासे फेनायितासाथे फेनायिताद्वे फेनायिताहे फेनायितास्वहे फेनायितास्महे। लृटि फेनायिष्यते फेनायिष्येते फेनायिष्यन्ते फेनायिष्यसे फेनायिष्येथे फेनायिष्यद्वे फेनायिष्ये फेनायिष्यावहे फेनायिष्यामहे। ततः लोटि फेनायतां फेनायेतां फेनायन्तां फेनायस्व फेनायेथां फेनायध्वम् फेनायै फेनायावहै फेनायामहै। विधिलिङि अफेनायत अफेनायताम् अफेनायन्त अफेनायथाः अफेनायेथां। पुनः वदामि प्रथमपुरुषादारभ्य अफेनायत अफेनायेताम् अफेनायन्त अफेनायथाः अफेनायेथाम् अफेनायध्वम् अफेनाये अफेनायावहि अफेनायामहि। विधिलिङि
फेनायेत फेनायेयातां फेनायेरन् फेनायेथाः फेनायेयाथां फेनायेध्वं फेनायेय फेनायेवहि फेनायेमहि आशीर्लिङ्गि फेनायिषीष्ठ फेनायिषीयास्तां फेनायिषीढ्वं फेनायिषीरन् फेनायिषीष्ठाः फेनायिषीयास्तां फेनायिषीढ्वं फेनायिषीय फेनायिषीवहि फेनायिषीमहि ततः लुङि अफेनायिष्ट अफेनायिषाताम् अफेनायिषत अफेनायिष्ठाः अफेनायिषाथाम् अफेनायिढ्वम् अफेनायिषि अफेनायिष्वहि अफेनायिष्महि ततः लृङि अफेनायिष्यत अफेनायिष्येताम् अफेनायिष्यन्त अफेनायिष्यथाः अफेनायिष्येथाम् अफेनायिष्यध्वम् अफेनायिष्ये अफेनायिष्यावहि अफेनायिष्यामहि इति इमानि रूपाणि भवन्ति। समीचीनम्। ततः एतत् सूत्रगतः विशेषः सम्पन्नः। अधुना अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। तत्र अग्रे सूत्रं भवति व्याख्याता इङ्गितं करोति शब्दवैर मूले पश्यामश्चेत् शब्दवैरकलहाभ्रकण्वमेघेभ्यः कर्णे इत्यस्ति सूत्रम्। समीचीनम्। सूत्रस्य पदच्छेदम् आदौ कुर्मः। तत्र शब्दवैरकलहाभ्रकण्वमेघेभ्यः इति पञ्चम्यन्तं पञ्चमीविभक्तेः बहुवचनान्तं भवति। करणे इति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति। तत्र शब्दवैरकलह अभ्रकण्वमेघ एतेषाम् इतरेतरयोगद्वन्द्वः भवति। समीचीनम्। कर्मणो रोमथतोभ्यां वृद्धिरोः इत्यतः कर्मणः इत्यनुवर्तते। कर्तुः क्यं सलोपश्चित्यतः क्यं इति च व्याख्याता कथयति करणं क्रिया। प्रकृते करणं नाम क्रिया इति साधकतमं करणम् इति न क्रिया इति तद् व्याख्यानात् निर्णीयते अपि च लक्ष्यानुसारम् अयं निर्णयः भवति। तदाह करोत्यर्थे इति तत्र मूले सूत्रार्थः द्रष्टव्यः। एभ्यः कर्मभ्यः एते कर्मभूताः एव अपेक्षिताः ये सूत्रे परिगणिताः। करोत्यर्थे क्यं स्यात् करोत्यर्थे क्यं इति प्रत्ययो भवति। कथयति तत्करोति इति णिचोपवादः तत्करोति तदा चष्टे इत्यनेन यः णिज् विधीयते तस्य णिचः अयं क्यापवादो भवति इति भावः। सम्यक् अस्तु। आदौ अत्र मूले यदेकम् उदाहरणं दत्तं तदादाय उदाहरणानि आदौ वदामः। ततः कः सिद्धान्तपक्षः अत्र चर्चयिष्यते तत् वयं पश्चात् द्रक्ष्यामः। मूले गते शब्दं करोति शब्दायते एवं खलु। अतः तत्र शब्द इति शब्दात् एतेन सूत्रेण क्यं प्रत्ययः कृसार्धातुयोर्दीर्घे दीर्घे सति शब्दाय इति नामधातुः क्यङन्तः सम्पन्नो भवति। रूपाणि वदामः। शब्दायते शब्दायेते शब्दायन्ते शब्दायसे शब्दायेथे शब्दायध्वे शब्दाये शब्दायावहे शब्दायामहे लिटि तत्रापि क्रीलिटि शब्दायां चक्रे शब्दायां चक्राते शब्दायां चक्रिरे शब्दायां चक्रिषे शब्दायां चक्राथे शब्दायां चक्रिड्वे शब्दायां चक्रे शब्दायां चक्रिवहे शब्दायां चक्रिमहे भुविलिटि शब्दायां बभूव शब्दायां बभूवतुः शब्दायां बभूवुः शब्दायां बभूविध शब्दायां बभूवतुः शब्दायां बभूव शब्दायां बभूव शब्दायां बभूविव शब्दायां बभूविम असिलिटि शब्दायामास शब्दायामासतुः शब्दायामासुः शब्दायामासिथ शब्दायामासतुः शब्दायामास शब्दायामास शब्दायामासिव शब्दायामासिम। समीचीनं। लुट आरभ्य रूपाणि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अस्माभिः अत्रैव उपसंहर्यते। मङ्गलं कुर्मः। श्रौत्रारहन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते नामधातुप्रकरणस्यास्य अस्माकं क्रमे एष त्रयोदशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।